नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथाकाव्यस्य द्वाविंशतिकथायाः विषये आलोचनां विधास्यामः। एतस्याः द्वाविंशतिकथायाः शीर्षकस्य नाम भवति जनन्याः ऋणं परिशोधनम् एव अशक्यम्। तर्हि आगच्छन्तु विषयारम्भं कुर्मः। रामनगर नाम्ना कश्चित् ग्रामः आसीत्। तस्मिन् ग्रामे किशोरः स्वमात्रा साकम् अतिष्ठत्। तौ द्वौ अतीव दरिद्रौ आस्ताम्। माता किशोराय उच्चशिक्षां दातुम् ऐच्छत्। अतः बहु परिश्रम्य पुत्रं न्यायशिक्षाम् इत्युक्ते लॉ एजुकेशन यावत् पाठयामास। पुत्रस्य न्यायवृत्तिः सम्यक् प्राचलत्। माता पुत्रौ अपि सन्तोषेण जीवनमतिवाहयामासतुः। एकदा किशोरः मातरमाहूय अवोचत्, त्वं कठिनं परिश्रमं कृत्वा मत्कृते धनव्ययं कृतवती। तत्सर्वं ऋणम् अहम् अवश्यमेव परिशोधयिष्यामि। तदनु किशोरः मातुः यथा किमपि असौविध्यं न स्यात् तदर्थं सर्वदा ध्यानम् अददात्। एतदनन्तरं मनसि चिन्तितवान्, मातुः ऋणम् इतः परं सर्वम् अहं परिशोधितवान् इति। एकदा किशोरः अपश्यत् माता खिन्ना अस्ति। अतः मातुः औदासीन्यम् अवलोक्य किशोरः दुःखस्य कारणं मातरम् अपृच्छत्। माता अब्रवीत्, पुत्र अद्य त्वं मया साकं निद्रां कुरु इति। किशोरः उक्तवान्, मातः अस्मात् त्वं दुःखिता असि वा इति। पुत्रः मातुः निकटे निद्रितुम् अङ्ग्यकार्षीत्। यदा पुत्रः निद्रितवान् तदा माता पुत्रम् अकथयत्, भोः पुत्र, पिपासा भवति, किञ्चित् जलं पायय। किशोरः आनन्देन उत्थाय एकेन चषकेन जलमानीय मातुः निकटे संस्थापयत्। माता किञ्चित् जलं पीत्वा अवशिष्टजलं शय्यायाम् अपातयत्। शय्या आर्द्रा जाता।
तथापि किशोराः निद्रितवान्। किंचित् कालात् परं माता पुनः पुत्रं किशोरम् उत्थाय अवोचत् पिपासा भवति, इतोपि किंचित् जलं पायय इति। किशोरः अवदत्, इदानीं जलं पीतवती, कथं पुनः पिपासा जायते। इत्थमुक्त्वा किशोराः एकचषकं जलमानीय मातुः निकटे स्थापितवान्। माता गण्डूसद्वयं पीत्वा पुनः अवशिष्टजलं शय्यायां पातितवती। पुत्रः किंचित् कोपेन अवदत्, माताः त्वम् एतादृशं किमर्थं करोषि। शय्या संपूर्ण एव आर्द्रा जाता, संपूर्णायामेव रात्रौ मां कष्टं त्वं ददासि इति। माता उक्तवती, अंधकारः आसीत्, अतः हस्तचषकः पतितः, तस्मात् शय्यायां जलं पतितम्। किशोरस्य कोपः अनेन नैव शान्तः जातः। किशोरः अवदत्, अहमन्यस्मिन् प्रकोष्ठे निद्रातुं शक्नोमि स्म, किन्तु तथा नैव अहम् अकरवम्। ते सर्वमेव सुखं दातुमैच्छम्, तथापि त्वं दुःखं मां ददासि। त्वं किं कष्टं दातुं त्वया सह मां निद्रातुम् आहूतवती। श्वः आरभ्य त्वं पृथक् निद्रास्यसि इति। पुत्रस्य वचनं निशम्य माता अभणत्, पुत्र त्वं मातुः ऋणं कदापि परिशोधनं कर्तुं न शक्नोषि। यदा त्वं शिशुः आसीः तदा शैत्यकाले शय्यां मूत्रेणार्द्रां कृतवान् आसीः। त्वं स्वपरिधानवस्त्रमपि आर्द्रमकरोः। अहमार्द्रवस्त्रं परिवर्त्य शुष्कवस्त्रं परिधापितवती। एकं दिनं नैव प्रतिमासं प्रतिवर्षं शय्या आर्द्रा आसीत्, तदा अहं शुष्कवस्त्रं वितीर्य शुष्कामकरवम्। अद्य तव शय्या आर्द्रा जाता इति हेतोः त्वं विरक्तो मयि भवसि, कष्टं ददामीति कथयसि इति। किशोरः एतच्छ्रुत्वा लज्जितः सन् मातुश्चरणयोः अपतत्। तथा मातुश्चरणौ स्पृष्ट्वा उवाच,
मातः त्वं समीचीनं वदसि तव ऋणं कदापि परिशोधनं कर्तुं न शक्नोमि अस्मादुच्यते मातृपितृऋणं तादृशमधिकं न भवति परिशोधनं यावच्च कठिनं कार्यं क्रियते न भवति मनबोधः मातापित्रोः पादयोः यस्य पूज्यता जगति स एव सुखी दुर्लभो भवति स च परमानंद संसारस्य इयं रीतिः शिक्ष्या सप्तस्वपि जन्मसु मातुः ऋणस्य परिशोधनं कर्तुं न शक्यते अद्य एतावत् पर्यन्तं 22 कथायाः विषये आलोचनां वयं कृतवन्तः श्वः 23 कथायाः विषये आलोचनां करिष्यामः अतः सर्वेभ्यः धन्यवादाः नमो नमः।